श्रीरामकर्णामृतं मङ्गलश्लोकाः। मङ्गलं भगवन् विष्णुर्मङ्गलं मधुसूदनः, मङ्गलं पुण्डरीकाक्षो, मङ्गलं गरुडध्वजः, मङ्गलं कौसलेन्द्राय महनीयगुणाब्धये, चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये, पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः, भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामचन्द्राय मङ्गलं। त्यक्तसाकेतवासाय चित्रकूटविहारिणे, सेव्याय सर्वयमिनां धीरोदात्ताय मङ्गलं। सौमित्रिणा च जानक्या चापबाणासिधारिणा, संसेव्याय सदा भक्त्या सानुजायास्तु मङ्गलं। दण्डकारण्यवासाय खण्डितामरशत्रवे, गृक्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं। सादरं शबरीदत्त फलमूलाभिलाषिने, सौलभ्यपरिपूर्णाय सत्वोद्युक्ताय मङ्गलं। हनुमत्समवेताय हरीशाभीष्टदायिने, बालिप्रमथनायास्तु महाधीराय मङ्गलम्। श्रीमते रघुवीराय सेतुलङ्घितसिन्धवे, जितराक्षसराजाय रणधीराय मङ्गलम्। आसाद्य नगरीं दिव्यमाभीक्ष्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलं। विभीषणकृते प्रीत्या विश्वभीष्टप्रदायिने, जानकी प्राणनाथाय सदा रामाय मङ्गलं। श्रीरामं त्रिजगद्गुरुं सुरवरं सीतामनोनायकं, श्यामाङ्गं शशिकोटिपूर्णवदनं चञ्चत्कलाकौस्तुभं, सौम्यं सत्यगुणोत्तमं सूसुरयूतीरे वंसतं प्रभुं, त्रातारं सकलार्थसिद्धिसहितं वन्दे रघूणां पतिं। श्रीराघवं दशरात्मजमप्रमेयं, सीतापतिं रघुवरान्यभयरत्नदीपम्, आजानुबाहुमरविन्ददलायताक्षं, रामं निशाचरविनाशकरं नमामि। श्रीरामचन्द्रं करुणाकर राघवेन्द्रं, राजेन्द्रचन्द्रं रघुवंशसमुद्रचन्द्रं, सुग्रीवनेत्रयुगलोत्पलपूर्णचन्द्रं, सीतामनः कुमुदचन्द्र नमो नमस्ते। सीतामनो मानसराजहंस, संसारसन्तापहर क्षमावन्, श्रीरामदैत्यान्तकशान्तरूप, श्रीतारक ब्रह्म नमो नमस्ते। विष्णो राघव वासुदेव नृहरे दैवोद्य चूडामणे, संसारानवकर्णधारक हरे कृष्णाय तुभ्यं नमः। सुग्रीवादिसमस्तवानरवरै संसेव्यमानं सदा, विश्वामित्रपराशरादि मुनिभिः संस्तूयमानं भजे। रामं चन्दनशीतलं क्षितिसुतां मोहाकरं श्रीकरं, वैदेही नयनारविन्दमहिरं सम्पूर्णचन्द्राननं, राजानं करुणासमेतनयनं सीतामनोनन्दनं, सीतादर्पणचारुगण्डललितं वन्दे सदा राघवम्। जानाति राम तव नाम रुचिं महेशो, जानाति गौतमसति चरणप्रभावं, जानाति दोर्बलपराक्रम मीशचापो, जानात्यमोघपटुबाणगतिं पयोधिः। माता रामो मत्पिता रामचन्द्रो, भ्राता रामो मत्सखा राघवेशः, सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं दैवं नैव जाने न जाने। विमलकमलनेत्रं विस्फुरनीलगात्रं, तपनकुलपवित्रं दानवद्वन्तमित्रं, भुवनशुभचरित्रं भूमिपुत्रीकलत्रं, दशरथवरपुत्रं नौमि रामाख्यमित्रं। मार्गे मार्गे शकिनां रत्नवेदी, वेद्यां वेद्यां किन्नरी बृन्दगीतं, गीते गीते मञ्जुलालापगोष्ठी, गोष्ठां गोष्ठां त्वत्कथा रामचन्द्रं। वृक्षे वृक्षे वीक्षिताः पक्षिसङ्गाः, सङ्गे सङ्गे मञ्जुलामोदवाक्यं, वाक्ये वाक्ये मञ्जुलालापगोष्ठी, गोष्ठां गोष्ठां त्वत्कथा रामचन्द्रं। दुरिततिमिरचन्द्रो दुष्टकं जातचन्द्रं, सुरकुवलयचन्द्र सूर्यवंशाब्दिचन्द्रः, स्वजननि विहचन्द्र शत्रुराजीवचन्द्रः, प्रणतकुमुदचन्द्रः पातु मां रामचन्द्रः।
కళ్యాణదం కౌశికయజ్ఞపాలం కాలానిధిం కాంచనశైలధీరం కంజాతనేత్రం కరుణాసముద్రం కాకుత్స్థరామం కలయామి చిత్తే రాజీవాయతలోచనం రఘువరం నీలోత్పలశ్యామలం మందారాంచితమండపే సులలితే సౌర్ణకే పుష్పకే ఆస్థానే నవరత్నరాజికచితే సింహాసనే సంస్థితం సీతాలక్ష్మణలోకపాలసహితం వందే మునీంద్రాం స్పదం ధ్యాయే రామం సుధాశుం నతసకలభవారణ్యతాపప్రహారం శ్యామం శాంతం సురేంద్రం సురముని వినుతం కోటిసూర్యప్రకాశం సీతాసౌమిత్రిసేవ్యం సురనరసుగమం దివ్యసింహాసనస్థం సాయాహ్నే రామచంద్రం స్మితరు చిరముఖం సర్వదా మే ప్రసన్నం ఇంద్రనీలమణి సన్నిభదేహం వందనీయమసకృన్ముని బృందేః లంబమాన తులసీవనమాలం చింతయామి సతతం రఘువీరం సంపూర్ణ చంద్రవదనం సరసీరుహాక్షం మాణిక్యకుండలధరం ముకుటాభిరామం చాంపేయ గౌరవసనం శరచాపహస్తం శ్రీరాచంద్రమనిషం మనసా స్మరామి మాతుః పార్శ్వే చరంతం మణిమయ శయనే మంజుభూషాంచితాంగం మందం మందం పిబంతం ముకులితనయనం స్తన్యమన్యస్తనాగ్రం అంగుళ్యాగ్రైః స్పృశంతం సుఖపరవశయా సస్మితాలింగితాంగం గాఢం గాఢం జనన్యా కలయతు హృదయం మామకం రామబాలం రామాభిరామం నయనాభిరామం వాచాభిరామం వదనాభిరామం సర్వాభిరామం చ సదాభిరామం వందే సదా దాశరథిం చ రామం రాశబ్దోచ్చారమాత్రేణ ముఖాన్నిర్యాతి పాతకాః పునః ప్రవేశభీత్యా చ మకారాస్తు కవాటవత్ అనర్ఘ మాణిక్య విరాజమాన శ్రీపాదుకాలాంకృతశోభనాభ్యాం అశేష బృందారక వందితాభ్యాం నమో నమే రామ పదాంబుజాభ్యాం చలత్కనక కుండలోల్లసిత దివ్యగండస్థలం చరాచర జగన్మయం చరణపద్మ గంగాశ్రయం చతుర్విధ ఫలప్రదం చరమపీఠమధ్యస్థితం చిదంశమఖిలాస్పదం దశరాత్మజం చింతయే సనందను మునిప్రియం సకలవర్ణ వేదాత్మకం సమస్త నిగమాగమ స్ఫురితతత్వ సింహాసనం సహస్రనయనాజ్ఞ జాద్యమర బృంద సంసేవితం సమష్టిపురవల్లభం దశరాత్మజం చింతయే జాగ్రత్స్వప్రసూషుప్తి కాల విలసత్వాత్మచిన్మాత్రకం చైతన్యాత్మక కమాది పాపరహితం భూభ్యాదిన్మాత్రకం శాంభవ్యాది సమస్తయోగకులకం సాంఖ్యాదితత్వాత్పరం శబ్దాత్వాచ్యమహం నమామి సతతం వ్యుత్పత్తి నాశాత్పరం ఇక్ష్వాకు వంశార్ణవ జాతరత్నం సీతాంగనాయౌవన భాగ్యరత్నం వైకుంఠరత్నం మమ భాగ్యరత్నం శ్రీరామరత్నం శిరసా నమామి ఇక్ష్వాకునందనం సుగ్రీవ పూజితం త్రైలోక్యరక్షకం సత్యసంధం సదా రాఘవం రఘుపతిం రాజీవలోచనం రామచంద్రం భజే రాఘవేశం భజే భక్తప్రియం భక్తసమాధిగమ్యం చింతాహరం చింతితకామధేనుం సూర్యేదుకోట్టి ద్యుతిభాస్వరం తం రామం భజే రాఘవ రామచంద్రం శ్రీరామం జనక చితీశ్వర సుతా వక్త్రాంబుజాహారిణం శ్రీమద్భానుకులాబ్ధి కౌస్తుభమణిం శ్రీరత్నవక్షస్థలం శ్రీకంఠాద్యమరోధరన్ త్రమ కుటాలంకార పాదాంబుజం శ్రీవత్సోజ్వలమింద్రనీలసదృశం శ్రీరామచంద్రం భజే రామచంద్రం చరితా కథామృతం లక్ష్మణాగ్రజ గుణానుకీర్తినం రాఘవేశ తవ పాదసేవనం సంభవతు మం జన్మ జన్మని అజ్ఞాన సంభవ భవాంబుది బాడభాగ్రి రవ్యక్తతత్వని కర ప్రణవాదిరూఢ సీతాసమేత మనుజేన హ్యుదంతరాలే ప్రాణప్రయాణసమయే మమ సన్నిధత్తే రామో మత్కులదైవతం సకరుణం రామం భజే సాదరం రామేణాఖిల ఘోర పాపనిహతి రామాయ తస్మై నమః రామాన్నాస్తి జగత్రయైకసులభో రామస్య దాసోऽస్మ్యహం రామే ప్రీతిరతీవ మే కులగురో శ్రీరామ రక్షస్వ మాం
वैदेही सहितं सुरद्रुमतले हैमे महामण्टपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यातं भरतादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरस्तु हनुमान्य पश्चात् सुमित्रासुत शत्रुघ्नो भरतश्च पार्श्वदलयोर्वाव्याधिकोणेष्वपि सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं केयूराङ्गदकङ्कणैर्मणिगणैर्विरोचमानं सदा राकापवर्ण चन्द्रकोटिसदृशं छत्रेण वैराजितं हेमस्तम्भसहस्रषोडशयुते मध्ये महामण्डपे देवेशं भरताभिः परिवृतं रामे भजे श्यामलं साकेते शरदिन्दुकुन्दधवले सौदे महामण्टपे पर्यस्था गुरुधूपधूमपटले कर्पूरदीपोज्ज्वले सुग्रीवाङ्गदवायुपुत्रसहितं सौमित्रिणा सेवितं लीलामानुषविग्रहं रघुपतिं रामं भजे श्यामलं शान्तं शारदचन्द्रकोटिसदृशं चन्द्राभिरामाननं चन्द्रां गार्गिविकासिकुण्डलधरं चन्द्रावतंसस्तुतं वीणापुस्तकसाक्ष्यसूत्रविलसद्व्याख्यानमुद्राकरं देवेशं भरताभिः परिवृतं रामं भजे श्यामलम् श्रीवत्साङ्कुमुदार कौस्तुभल सत्पीताम्बरलाङ्कृतं नानारत्नविराजमानमुकुटं नीलाम्बुदश्यामलं कस्तूरिगणसारचर्चिततनुं मन्दारमालाधरं कन्दर्पायुतसुन्दरं रघुपतिं सीतासमेतं भजे सन्दानन्ददेवे सहस्रारपद्मे गलच्चन्द्रपीयूषधारामृतान्ते स्थितं राममूर्तिं निषेवे न्यदैवं न सेवे सुधाभासितदीप्तमध्ये विमाने सुपर्वालिवृक्षोज्ज्वले शेषतल्पे निषन्नं रमाकं निषेवे न्यदैवं न सेवे चिदंशं समानन्दमानन्दनकन्दं सुषुम्नाख्यरङ्गद्रातराले च हंसं सचक्रं सुशङ्कं सपीताम्बराङ्कं परं चान्यदैवं न जाने चतुर्वेदकूटो लसत्कारणाख्यं स्वरदिव्यवैमानिके भोगितल्पे परन्धाममूर्तिं निषन्नं निषेवेऽन्यदैवं न सेवे सिंहासनस्थं सुरसेविताव्यं तालाङ्कृतपादपद्मं सीतासमेतं शशिसूर्यनेत्रं रामं भजे राघवरामचन्द्रं रामं पुराणपुरुषं रमणीयवेषं राजाधिराजमकुटार्चितपादपीठं सीतापतिं सुनयनं जगदेकवीरं श्रीरामचन्द्रमनिशं कलयामि चित्ते परानन्दवस्तुस्वरूपादिसाक्षिं परब्रह्मगम्यं परं ज्योतिमूर्तिं पराशक्तिमित्राप्रियाराधिताग्रिं परं धामरूपं भजे रामचन्द्रं मन्दस्मितं कुण्डलगण्डभागं पीताम्बरं भूषणभूषिताङ्गं नीलोत्पलाङ्गं भुवनैकमित्रं रामं भजे राघवरामचन्द्रम् अचिन्तम् अव्यक्तमनन्तरूपमद्वैतमानन्दमनादिगम्यं पुण्यस्वरूपं पुरुषोत्तमाख्यं रामं भजे राघवरामचन्द्रम् रामं राक्षसमर्दनं रघुपतिं शाकारिविध्वंसिनं सुग्रीवेप्सितराज्यदं सुरपतेः पुत्रान्तकं शाङ्गिनं भक्तानामभयप्रदं भयहरं पापौघविध्वंसिनं सीतासेवितपादपद्मयुगलं रामं भजे श्यामलं कन्दर्पायुतकोटिकोटितुलितं कालाम्बुदश्यामलं कम्बुग्रीवमुदारकौस्तुभधरं कर्णावतं सोल्पलं कस्तूरीतिलकोज्ज्वलं स्मितमुखं चिन्द्रमुद्रयालङ्कृतं सीतालक्ष्मणवायुपुत्रसहितं सिंहासनस्थं भजे साकेते नवरत्नपङ्क्तिखचिते चित्रध्वजालाङ्कृते वासे स्वर्णमये दलाष्टललिते पद्मे विमानोत्तमे आसीनं भरताभिसोदरजनैः शाकमृगैः किन्नरैः दिक्पालैर्मुनिपुङ्गवैर्नृपगणैः संसेव्यमानं भजे कस्तूरीगणसार
కుమల సంచీచందనాలాంకృతం కందర్పాదికసుందరం గణనిభం కాకుస్థవంశధ్వజం కళ్యాణాంబరవేష్టితం కమలయాయుక్తం కళావల్లభం కళ్యాణాచలకార్ముకప్రియసకం కళ్యాణరామం భజే. ముక్తేర్మూలం మునివరహ్యదానందకందం ముకుందం కూటస్థాఖ్యం సకలవరదం సర్వచైతన్యరూపం నాదాతీతం కమలనిలయం నాదనాందాంతతత్వం నాదాతీతం ప్రకృతిరహితం రామచంద్రం భజేహం. తారాకారం నిలయం తత్వమస్యాదిలక్ష్యం శబ్దావాచ్యం త్రిగుణరహితం వ్యోమమంగుష్టమాత్రం నిర్వాణాఖ్యం సుగుణం గుణన్ వ్యోమ రంధ్రాంతరస్థం సౌషుప్నాంతః ప్రణవసహితం రామచంద్రం భజేహం. నిజానందాకారం నిగమతురగారాదితపథం పరబ్రహ్మానందం పరమపదగం పాపహరణం కృపాపారావారం పరమపురుషం పద్మనిలయం భజే రామం శ్యామం ప్రకృతిరహితం నిర్గుణమహం. సాకేతే నగరే సమస్తమహిమాదరే జగన్మోహనే రక్తస్తంభసహస్రమంటప మహాసింహాసనే సాంబుజే విశ్వామిత్రవసిష్ఠ గౌతమ సుకవ్యాసాదిర్భిర్మౌనిభిः ధ్యేయం లక్ష్మణలోకపాలసహితం సీతాసమేతం భజే. రామం శ్యామాభిరామం రవిశశినయనం కోటిసూర్యప్రకాశం దివ్యం దివ్యాస్రపాణిం శరముఖశరదిం చారుక్కో దండహస్తం కాలం కాలాగ్నిరుద్రం రిపుకులదహనం విఘ్నవిచ్ఛేదదక్షం భీమం భీమాట్టహాసం సకలభయహరం రామచంద్రం భజేహం. శ్రీరామం భువనైకసుందరతనుం దారాధర శ్యామలం రాజీవాయతలోచనం రఘువరం రాకేందుబింబాననం కోదండాది నిజాయుధాశ్రిత భుజే భ్రాత్రం విదేహాత్మజ దీశం భక్తజనావనం రఘువరం శ్రీరామచంద్రం భజే. పద్మాసనస్థం సురసేవితవ్యం పద్మాలయానందకటాక్షవీక్షం గంధర్వవిద్యాధరగీయమానం రామం భజే రాఘవ రామచంద్రం అనంతకీర్తిం వరదం ప్రసన్నం పద్మాసనం సేవక పారిజాతం రాజాదిరాజం రఘువీరకేతుం రామం భజే రాఘవ రామచంద్రం సుగ్రీవమిత్రం సుజనానురూపం లంకాహరం రాక్షసవంశనాశం వేదాశ్రయాంగం విపులాయతాక్షం రామం భజే రాఘవ రామచంద్రం. సకృత్ప్రణతరక్షయాం ఛాయాం సాక్షి యస్య విభీషణః సాపరాధప్రతీకారः స శ్రీరామో గతిర్మమ. ఫలమూలాశినౌ దాంతౌ తాపసౌ ధర్మచారిణౌ రక్షకులవిహంతారౌ భ్రాతరౌ రామలక్ష్మణౌ తరుణౌ రూపసంపన్నౌ సుకుమారౌ మహాబలౌ పుండరీకవిశాలాక్షౌ చీరకృష్ణాంజినాంబరౌ కౌసల్యానయనేందుం దశరథముఖారవిందమార్తాండం సీతామానససం సహంసం రామం రాజీవలోచనం వందే. భర్జనం భవబీజానాం మార్జనం సుఖ సంపదాం తర్జనం యముదూతానాం రామ రామేతి కీర్తినం న జానే జానకీ జానే రామ త్వన్నామ వైభవం సర్వేషో భగవాన్ శంభుర్ వాల్మీకిర్వేత్తి వా నవాం కరతలదృపచాపం కాలమేఘస్వరూపం సరసిజదలనేత్రం చారుహాసం సుగాత్రం విచినుతవనవాసం విక్రమోదగ్రవేషం ప్రణమతి రఘునాథం జానకీ ప్రాణనాథం. విద్యుత్స్ఫురన్మకరకుండలదీప్తచారు గండస్థలం మణికిరీట విరాజమానం పీతాంబరం జలధనీల ముదారకాంతిం శ్రీరామచంద్రమనిషం కలయామి చిత్తే. రత్నోల్లసజ్వలితకుండల ఘంటభాగం కస్తూరికా తిలకశోభితఫాలభాగం కర్ణాంతదీర్ఘనయనం కరుణాకటాక్షం శ్రీరామచంద్రం ముఖమాత్మని సన్నిధత్తం. వైదేహీ సహితం చ లక్ష్మణయుతం కైకేయీ పుత్రాన్వితం సుగ్రీవం చ విభీషణానిలసుతౌ నీలం నలం సాంగదం విశ్వామిత్రవశిష్ఠ గౌతమ భరద్వాజాదికాన్ మానయన్ రామో మారుతి సేవితః స్మరతు మాం సామ్రాజ్యసింహాసనే. సకలగుణనిదానం యోగిభిస్తూయమానం భజితసురవిమానం రక్షితేంద్రాదిమానం మహితవృషభయానం సీతాయ శోభమానం స్మరతు హృదయభానుం బ్రహ్మరామాభిరామం.
श्रीदशकुमुदचन्द्रो दानवाम्भोजचन्द्रो दुरिततिमिरचन्द्रो योगिनां ज्ञानचन्द्रः प्रणतनयनचन्द्रो मैथिलीनेत्रचन्द्रो दशमुखरिपुचन्द्रं पातु मां रामचन्द्रः। यन्नामैव सहस्रनाम सदृशं यन्नाम वैदेस्समं यन्नामाङ्कितवाक्यमासुरबल श्रीगर्भविच्छेदनं यन्नामश्चपचार्यभेदरहितं मुक्तिप्रदानोज्ज्वलं तन्नामालागु राम राम रमणं श्रीरामनामामृतं राजीवनेत्र रघुपुङ्गव रामभद्र राकेन्दुबिम्बसदृशानन नीलगात्र रामाभिराम रघुवंशसमुद्भवत्वं श्रीरामचन्द्रं मम देहि करालवलम्बं माणिक्यमञ्जीरपदारविन्दं रामार्कसम्फुल्लमुखारविन्दं भक्ताभयप्रापिकरारविन्दां देवीं भजे राघववल्लभां तां जयतु विजयकारी जानकी मोदकारी तपनकुलविहारी दण्डकारण्यचारी दशवदनकुटारी दैत्यविच्छेदकारी मणिमकुटकधारी चण्डकोदण्डधारी रामः पिता रघव एव माता रामस्तु बन्धुश्च सखाहितश्च रामो गुरुर्मे परमं च दैवं रामं विना नान्यहं स्मरामि। श्रीराम मे त्वं हि पिता च माता श्रीराम मे त्वं हि सुहच्च बन्धुः श्रीराम मे त्वं हि गुरुश्च गोष्ठी श्रीराम मे त्वं हि समस्तमेव। रामचन्द्रचरितामृतपानं सोमपानशतकोटिसमानं सोमपानशतकोटिभिरिया जन्मनैति रघुनायकनाम्ना राम राम दयासिन्धो रावणारे जगत्पते त्वत्पादकमलासक्तिर् भवेज्जन्मनि जन्मनि श्रीरामचन्द्रेति दयापरेति भक्तप्रियेति भवबन्धनमोचनेति नातेति नागशयनेति सदास्तुवन्तं मां पाहि भीतमनिशं कृपणं कृपालो अयोध्यानाथ राजेन्द्रं सीताकान्त जगत्पते श्रीराम पुण्डरीकाक्ष रामचन्द्रं नमोऽस्तु ते। हे राम हे रमण हे जगदेक वीर हे नाथ हे रघुपते करुणालवाल हे जानकी रमण हे जगदेक बन्धो मां पाहि दीनमनिशं कृपणं कृतघ्नं। जानाति राम तव तत्त्वगतिं हनुमान् जानाति राम तव सख्यगतिं कपीशः जानाति राम तव युद्धगतिं दशास्यो जानाति राम धनदानुज एव सत्यं। सेव्यं श्रीराममन्त्रं श्रवणशुभकरं श्रेष्ठसुज्ञानिमन्त्रं स्तव्यं श्रीराममन्त्रं नरकदुरितदुर्वारनिर्घातमन्त्रं भव्यं श्रीराममन्त्रं भजतु भजतु संसारनिस्तारमन्त्रं दिव्यं श्रीराममन्त्रं दिवि भुवि विलसन्मोक्षरक्षैकमन्त्रं निखिलनिलयमन्त्रं नित्यतत्त्वाख्यमन्त्रं भवकुलहरमन्त्रं भूमिजाप्राणमन्त्रं पवनजनुतमन्त्रं पार्वतीमोक्षमन्त्रं पशुपतिनिजमन्त्रं पातु मां राममन्त्रं प्रणवनिलयमन्त्रं प्राणनिर्वाणमन्त्रं प्रकृतिपुरुषमन्त्रं ब्रह्मरुद्रेन्द्रमन्त्रं प्रकटदुरितरागद्वेषनिर्नाशमन्त्रं रघुपतिनिजमन्त्रं राम रामेति मन्त्रं दशरथसुतमन्त्रं दैत्यसंहारमन्त्रं विबुध विनुतमन्त्रं विश्वविख्यातमन्त्रं मणिगुणनुतमन्त्रं मुक्तिमार्गेकमन्त्रं रघुपतिनिजमन्त्रं राम रामेति मन्त्रं संसारसागरभयापह विश्वमन्त्रं साक्षान्मुमुक्षुजनसेवितसिद्धमन्त्रं सारङ्गहस्तमुखहस्तनिवासमन्त्रं कैवल्यमन्त्रमनिशं भज राममन्त्रं जयतु जयतु मन्त्रं जन्मसाफल्यमन्त्रं जननमरणभेदक्लेशविच्छेदमन्त्रं सकलनिगममन्त्रं सर्वशास्त्रैकमन्त्रं रघुपतिनिजमन्त्रं राम रामेति मन्त्रं जगति विशदमन्त्रं जानकी प्राणमन्त्रं विबुधविनुतमन्त्रं विश्वविख्यातमन्त्रं दशरथसुतमन्त्रं दैत्यसंहारमन्त्रं रघुपतिनिजमन्त्रं राम रामेति मन्त्रं ब्रह्मादियोगिमुनिपूजितसिद्धमन्त्रं दारिद्र्यदुःखभवरोगविनाशमन्त्रं संसारसागरसमुद्र
तरणैकमन्त्रं वन्दे महाभयहरं रघुराममन्त्रं शत्रुच्छेदैकमन्त्रं सरसमुपनिषद्वाक्य सम्पूज्य मन्त्रं संसारोत्तारमन्त्रं समुचितसमये सङ्गनिर्याणमन्त्रं सर्वेष्वैर्कमन्त्रं व्यसनभुजगसन्दष्टसंत्राणमन्त्रं जिह्ने श्रीराममन्त्रं जप जप सफलं जन्मसाफल्यमन्त्रं नित्यं श्रीराममन्त्रं निरुपममधिकं नीतिसुज्ञानमन्त्रं सत्यं श्रीराममन्त्रं सदमलहृदये सर्वदारोग्यमन्त्रं स्तुल्यं श्रीराममन्त्रं सुललितसुमन सौख्यसौभाग्यमन्त्रं पठ्यं श्रीराममन्त्रं पवनजवरदं पातु मां राममन्त्रं व्यामोहप्रशमोषगं मुनिमनोवृत्तिप्रवृत्त्यौषधं दैत्योन्मूलकरौषधं भवभयप्रध्वंसनैकौषधं भक्तानन्दकरौषधं त्रिभुवने सञ्जीवनैकौषधं श्रेयःप्राप्तिकरौषधं पिब मनः श्रीराम नामोषधं सकलभुवनरत्नं सर्वशास्त्रार्थरत्नं समरविजयरत्नं सच्चिदानन्दरत्नं दशमुखहररत्नं दानवारातिरत्नं रघुकुल नृपरत्नं पातु मां रामरत्नं सकलभुवनरत्नं सच्चिदानन्दरत्नं सकलहृदयरत्नं सूर्यबिम्बातरत्नं विमलसुकृतरत्नं वेदवेदान्तरत्नं पुरहरजपरत्नं पातु मां रामरत्नं निगमशिखररत्नं निर्मलानन्दरत्नं निरुपमगुणरत्नं नादनादान्तरत्नं दशरथकुलरत्नं द्वादशान्तस्तरत्नं पशुपतिजपरत्नं पातु मां रामरत्नं शतमुखसुतरत्नं षोडशान्तस्तरत्नं मुनिजनजपरत्नं मुख्यवैकुण्ठरत्नं निरुपमगुणरत्नं नीरजान्तस्तरत्नं परमपदविरत्नं पातु मां रामरत्नं सकलसुकृतरत्नं सत्यवाक्यार्थरत्नं शमदमगुणरत्नं शाश्वतानन्दरत्नं प्रणयनिलयरत्नं प्रस्फुटद्योतिरत्नं परमपदविरत्नं पातु मां रामरत्नं निगमशिखररत्नं नित्यमाशास्यरत्नं जननृतनृपरत्नं जानकीरूपरत्नं भुवनवलयरत्नं भूभूजामेकरत्नं रघुकुलवररत्नं पातु मां रामरत्नं विशालनेत्रं परिपूर्णगात्रं सीताकलत्रं सुरवैरिजैत्रं कारुण्यपात्रं जगतः पवित्रं श्रीरामरत्नं प्रणतोऽस्मि नित्यं हे गोपालक हे दयाजलनिधे हे सद्गुणाम्बोनिधे हे दैत्यान्तक हे विभीषण दया परीण हे भूपते हे वैदेहसुता मनोजविहते हे कोटिमाराकृते हे नव्याम्बुजनेत्र पालय परं जानामि न त्वां विना यस्य किञ्चिदपि नो हरणीयं कर्म किञ्चिदपि नो चरणीयं रामनाम च सदा स्मरणीयं लीलया भवजलं तरणीयं दशरथसुतमीशं दण्डकारण्यवासं शतमकमणिनीलं जानकी प्राणलोलं सकलभुवनमोहं सन्नुताम्बोधदेहं बहुलनुतसमुद्रं भावये रामभद्रं विशालनेत्रं परिपूर्णगात्रं सीताकलत्रं सुरवैरिजैत्रं जगत्पवित्रं परमात्मतन्त्रं श्रीरामचन्द्रं प्रणमामि चित्ते जय जय रघुराम श्रीमुखाम्भोजबानो जय जय रघुवीर श्रीमदम्भोजनेत्र जय जय रघुनाथ श्रीकराभ्यार्चिताग्रि जय जय रघुवर्य शीश श्रीश कारुण्यसिन्धो साकेते नगरे समस्तसुखदे हर्म्येऽम्बकोटिद्युते नक्षत्रग्रहपङ्क्तिलग्रशिखरे चान्तर्यपङ्केरुहे वाल्मीकात्रिपराशरादिमुनिभिः संसेव्यमानं स्थितं सीतालङ्कृतवामभागमनिशं रामं भजे तारकं वैकुण्ठे नगरे सुरद्रमतले चानन्दवप्रान्तरे नानारत्नविनिर्मितस्फुटपट्टुप्राकार संवेष्टिते सौन्देपोलशेषतल्पललिते नीलोत्पलच्छादिते पर्यङ्के शयनं रमादिसहितं रामं भजे तारकं वन्दे राममनादिपूरुषमञ्जं वन्दे रमानायकं वन्दे हारिकिरीटकुण्डलधरं वन्दे सुनीलद्युतिं वन्दे चापकलम्बकोज्ज्वलकरं वन्दे जगन्मङ्गलं वन्दे पङ्क्तिरथात्मजं मम गुरुं वन्दे सदा राघवं वन्दे शौनकगौतमाद्यविनुतं
वन्दे घनश्यामलं वन्दे तारकपीठमध्यनिलयं वन्दे जगन्नायकं वन्दे भक्तजनौघदेवीवटपं वन्दे धनुर्वल्लभं वन्दे तत्त्वमसीति वाक्यजनकं वन्दे सदा राघवं वन्दे सूर्यशशाङ्कलोचनयुगं वन्दे जगत्पावनं वन्दे पत्रसहस्रपद्मनिलयं वन्दे पुरारिप्रियं वन्दे राक्षसवंशनाशनकरं वन्दे सुधाशीतलं वन्दे देवकप्रीद्रकोटिविनुतं वन्दे सदा राघवं वन्दे सागरगर्भभङ्गाभिषिकं वन्दे जगज्जीवनं वन्दे कौशिकयागरक्षणकरं वन्दे गुरुणां गुरुं वन्दे बाणशरासनोज्ज्वलकरं वन्दे जटावल्कलं वन्दे लक्ष्मणभूमिजान्वितमहं वन्दे सदा राघवं वन्दे पाण्डरपुण्डरीकनयनं वन्दे च बिम्बाननं वन्दे कम्बुगलं कराज्वयुगलं वन्दे ललाटोज्ज्वलं वन्दे पीतदुकूलमम्बुदनिमं वन्दे जगन्मोहनं वन्दे कारणमानुषोज्ज्वलतनुं वन्दे सदा राघवं वन्दे नीलसरोजकोमलरुचिं वन्दे जगद्वन्दितं वन्दे सूर्यकुलाब्धिकौस्तुभमणिं वन्दे सुराराधितं वन्दे पातकपञ्चकप्रहरणं वन्दे जगत्कारणं वन्दे विंशतिपञ्चतत्त्वरहितं वन्दे सदा राघवं वन्दे साधकवर्गकल्पकतुरं वन्दे त्रिमूर्त्यात्मकं वन्दे नादलयान्तरस्थलगतं वन्दे त्रिवर्गात्मकं वन्दे रागविहीनचित्तसुलभं वन्दे सभानायकं वन्दे पूर्णदयामृतार्णवमहं वन्दे सदा राघवं वन्दे सात्विकतत्त्वमुद्रिततनुं वन्दे सुधादायकं वन्दे चारुचतुर्भुजं मणिनिभं वन्दे षडज्जास्थितं वन्दे ब्रह्मा पिपीलकादिनिलयं वन्दे विराटिविग्रहं वन्दे पन्नगतल्पशायिनमहं वन्दे सदा राघवं मन्दारमूले मणिपीठसंस्थं सुधाप्लुतं दिव्यविराक्तरूपं संबिन्दुनादान्तकलान्ततुर्यं मूर्तिं भजेऽहं रघुवंशरत्नं नादं नादविनीलचित्तपवनं नादान्तत्वप्रियं नामाकारविवर्जितं नवघनश्यामाङ्गनादप्रियं नादाम्बोजमरन्दमत्तविलसद्भृगं मदान्तस्थितं नादान्तध्रुवमण्डलाज्जरुचिरं रामं भजे तारकं नानाभूतहृदज पद्मनिलयं नामोज्ज्वलाभूषणं नामस्तोत्रपवित्रतत्त्रिभुवनं नारायणाष्टच्चरं नादान्ते दुङ्गलत्सुधाप्लुततनुं नानात्मचिन्मात्रकं नानाकोटियुगान्तभानुसदृशं रामं भजे तारकं वेद्यं वेदगुरुं विरिञ्चजनकं वेदान्तमूर्तिं स्फुरद्वेदं वेदकलापमूलमहिमाधारान्त कंदांकुरं वेदशृङ्गसमानशेषशयनं वेदान्तवेदात्मकं वेदाराधितपादपङ्कजमहं रामं भजे तारकं मज्जीवं मदनुग्रहं मददीपं मद्भावनं मत्सुखं मत्तातं मम सद्गुरुं मम वरं मोहान्धविच्छेदनं मत्पुण्यं मदनेकबान्धवजनं मज्जीवनं मन्निधिं मत्सिद्धिं मम सत्कर्म सुकृतं रामं भजे तारकं नित्यं नीरजलोचनं निरुपं नीवारशुकोपमं निर्भेदानुभवं निरन्तरगुणं नीलाङ्गरागोज्ज्वलं निष्पापं निगमागमार्चितपदं नित्यात्मकं निर्मलं निष्पुण्यं निखिलं निरञ्जनपदं रामं भजे तारकं ध्याये त्वां हृदयाम्बुजे रघुपतिं विज्ञानदीपाङ्कुरं हंसो हंस परम्परादिमहिमाधारं जगन्मोहनं हस्ताम्बोजगदाच्चकरुमतलं पीताम्बरं कौस्तुभं श्रीवत्सं पुरुषोत्तमं मणिनिभं रामं भजे तारकं सत्यज्ञानमनन्तमच्युतमजं चाव्याङ्कृतं तत्परं कूटस्थादिसमस्तसाक्षिमनघं साक्षाद्विराट्तत्त्वं वेद्यं विश्वमयं स्वलीनभुवनस्वराज्यसौख्यप्रदं पूर्णं पूर्णतरं पुराणपुरुषं रामं भजे तारकं रामं राक्षसवंशनाशनकरं राकेन्दुबिम्बाननं रक्षोरिं रघुवंशवर्धनकरं रक्ताधरं राघवं राधात्यात्मनिवासिनं रविनिभं रम्यं रमानायकं रन्ध्रात्तर्गतशेषशायिनमहं रामं भजे तारकं ओतप्रोतसमस्तवस्तुनिचयम् ओङ्कारबीजाक्षरम् ओङ्कारप्रकृतिं षडक्षरहितम् ओङ्कारकन्दांकुरम् ओङ्कारस्फुटभूर्भुवः सुपरितं
औदत्रयाराधितं ओङ्कारोज्ज्वलसिंहपीठनिलयं रामं भजे तारकम् सिंहासनस्थं मुनिसिद्धसेव्यं रक्तोत्पलाम्लङ्कृतपादपद्मं सीतासमेतं शशिसूर्यनेत्रं रामं भजे राघवरामचन्द्रं श्रीरामभद्राश्रितसद्गुरूणां पादारविन्दं भजतां नराणाम् आरोग्यमैश्वर्यमणितं कीर्ति रन्ते च विष्णो पदमस्ति सत्यं दशरथवरपुत्रं जानकी सत्कलत्रं दशमुखहरदक्षं पद्मपत्रायताक्षं करधृतशरचापं चारुमुक्ताकलापं रघुकुलनृवरेण्यं राममीरे शरण्यं दशमुखगजसिंहं दैत्यगर्वातिरंहं कदनभयदहस्तं तारकब्रह्मशस्तं मणिकचितकिरीटं मञ्जुलालापवाटं दशरथकुलचन्द्रं रामचन्द्रं भजेऽहं रामं रक्तसरोरुहाक्षममलं लङ्कादिनाथान्तकं कौसल्यानयनोत्सुकं रघुवरं नागेन्द्रतल्पस्थितं वैदेहीकुचकुम्भकुङ्कुमरजोऽलङ्कारहारं हरिं मायामानुषविग्रहं रघुपतिं सीतासमेतं भजे रामं राक्षसमर्दनं रघुवरं दैतेयविध्वंसिनं सुग्रीवेत्सितराज्यतं सुरपतेर्भीत्यन्तकं शाङ्गिनं भक्तानामभयप्रदं भयहरं पापोगविध्वंसिनं सामीरीस्तुतपादपद्मयुगलं सीतासमेतं भजे यत्पादाम्बुजरेणुना मुनिसति मुक्तिगतां जन्मः पुण्यं पातकनाशनं त्रिजगतां भाति स्मृतं पावनं स्मृत्मा राघवम प्रमेयममलं पूर्णेन्दुमन्दस्मितं तं रामं सरसीरुहाक्षममलं सीतासमेतं भजे वैदेहीकुचमण्डलाग्रविलसन्माणिक्यहस्ताम्बुजं चंचत्कङ्कणहारनूपुरलसत्केयूरहारान्वितं दिव्यश्रीमणिकुण्डलोज्ज्वलमहाभूषा सहस्रान्वितं वीरश्रीरघुपुङ्गवं गुणनिधिं सीतासमेतं भजे वैदेहीकुचमण्डलोपरिलसन्मणिमाणिक्यहारावली मध्यस्थं नवनीतकोमलरुचिं नीलोत्पलश्यामलं कन्दर्पायुतकोटिसुन्दरतनुं पूर्णेन्दुबिम्बाननं कौसल्याकुलभूषणं रघुपतिं सीतासमेतं भजे दिव्यारण्ययतीन्द्रनामनगरे मध्ये महामण्टपे स्वर्णस्तम्भसहस्रषोडशयुते मन्दारमूलाश्रिते नानारत्नविचित्रनिर्मलमहासिंहासने संस्थितं सीतालक्ष्मणसेवितं रघुपतिं सीतासमेतं भजे तिलकं कदीं प्रहरणं कारुण्यवारां निधिं क्षीराम्बोधिसुतामुखाज्जमधुपं कल्याणसम्पन्निधिं कौसल्यानयनोत्सुकं कपिवरत्राणं महापौरुषं कौमारप्रियमर्ककोटिसदृशं सीतासमेतं भजे विद्युत्कोटिदिवाकरद्युतिनिभं श्रीकौस्तुभालाङ्कृतं योगीन्द्रैः शयनकादिभिः परिवृतं कैलासनाथप्रियं मुक्तारत्नकिरीटकुण्डलधरं ग्रैवेयहारान्वितं वैदेहीकुचसन्निवासमनिशं सीतासमेतं भजे मेघश्यामलमम्बुजातनयनं विस्तीर्णवक्षस्थलं बाहुद्वन्द्वविराजितं सुवदनं शोणाङ्घ्रिपङ्केरुहं नानारत्नविचित्रभूषणयुतं कोदण्डबाणाङ्कितं त्रैलोक्यप्रतिमानसुन्दरतनुं सीतासमेतं भजे वैदेहीयुतवामभागमतुलं मन्दारुमन्दारकं वन्दे प्रस्तुतकीर्ति तच्छायानुकारिप्रभं वैदेहीकुचकुङ्कुमाङ्कितमहोरस्कं महाभूषणं वेदान्तैरूपगीयमानमसकृत् सीतासमेतं भजे देवानां हितकारणेन भुवने धृत्वावतारं ध्रुवं रामं कौशिकयज्ञविघ्नदलनं तत्ताटकासंहरं नित्यं गौतमपत्रिशापतल श्रीपादरेणुं शुभं शम्भोरुत्कटचापखण्डन महासत्वं भजे राघवं श्रीरामं नवरत्नकुण्डलधरं श्रीराम रक्षामणिं श्रीरामं च सहस्रभानुसदृशं श्रीरामचन्द्रोदयं श्रीरामं श्रुतकीर्तिमाकारमहं श्रीराममुक्तिपदं श्रीरामं रघुनन्दनं भयहरं श्रीरामचन्द्रं भजे राममिन्दीवरश्यामं राजीवयतलोचनं
जाघोषनिर्जितारातिं जानकी रमणं भजे दीर्घबाहुमरविन्दलोचनं दीनवत्सलमनाथरक्षकं दीक्षितं सकललोकरक्षणे दैवतं दशरात्मजं वन्दे प्रातस्मरामि रघुनाथमुखारविन्दं मन्दस्मितं मधुरभाषविशालफालं कर्णाबलं विचलकुण्डलाङ्गण्डभागं कर्णान्तदीर्घनयनं नयनाभिरामं प्रातर्भजामि रघुनाथकरारविन्दं रक्षोगणाय भयदं वरदं निजेभ्यः यद्राजसंसदि विविद्य महेश्च चापं सीताकरग्रहणमङ्गलमापसद्यः प्रातर्नमामि रघुनाथपदारविन्दं पद्माङ्कुशादि शुभरेखशुभावहं च योगीन्द्रमानसमध्रुवतसेव्यमानं शापापहं सपदि गौतमधर्मपत्याः प्रातर्वदामि वचसा रघुनाथनाम वाग्दोषहारि सकलं कलुषं निहृत् यत्पार्वती स्वपतिना सह भोक्तुकामा प्रीत्या सहस्रहरिनाम समं जजाप प्रातश्रये श्रुतिनुतं रघुनाथमूर्तिं नीलाम्बुदोत्पलसिते तररत्ननीलाम् आमुक्तमौक्तिकविशेषविभूषणाढ्यां ध्येयां समस्तमुनिभिर्निजमृत्युमुख्यैः रघुकुलवर्णातो जानकी प्राणनाथः पितृवचनविधाता केशराज्यप्रदाता प्रतिनिशिचरनाशः प्राप्तराज्यप्रवेशो विहितभुवनरक्षः पातु पद्मायताक्षः कुवलयदलनीलः पीतवासः वासः स्मितास्यो विविधरुचिरभूषाभूषितो दिव्यमूर्तिः दशरथकुलनाथो जानकी प्राणनाथो निवसतु मम चित्ते सर्वदा रामचन्द्रः जयतु रामो जानकी वल्लभोऽयं जयतु रामचन्द्रचूडार्चिताङ्घ्रिः जयतु वाणी नाथनाथः परात्मा जयतु रामो नाथनाथः कृपालुः वदतु वाणी राम रामेति नित्यं जयतु चित्तं रामपादारविन्दं नमतु देहं सन्ततं रामचन्द्रं न भवतु मम पापं जन्मान्तरेषु आनन्दरूपं वरदं प्रसन्नं सिंहेक्षणं सेवकपारिजातं नीलोत्पलाङ्गं भुवनैकमित्रं रामं भजे राघव रामचन्द्रं लङ्काविरामं रणरङ्गभीमं राजीवनेत्रं रघुवंशमित्रं कारुण्यमूर्तिं करुणाप्रपूर्तिं श्रीरामचन्द्रं शरणं प्रपद्ये सुग्रीवमित्रं परमं पवित्रं सीताकलत्रं नवहेमसूत्रं कारुण्यपात्रं शतपत्रनेत्रं श्रीरामचन्द्रं शिरसा नमामि। श्रीराघवेति रमणेति रघुद्वहेति रामेति रावणहरेति रमाधवेति साकेतनाथ सुमुखेति च सुव्रतेति वाणी सदा वदतु राम हरे हरेति श्रीरामनामामृतं मन्त्रबीजं सञ्जीवनं चेन्मनसि प्रतिष्ठं हालाहलं वा प्रलयानलं वा मृत्योर्मुखं वा वितती करोति किं योगशास्त्रैः किमशेषविद्या किं यागगङ्गादिविशेषतीर्थैः किं ब्रह्मचर्याश्रमसञ्चरेण भक्तिर्न चेत्ते रघुवंशकीर्त्याम् इदं शरीरं श्लथसन्धिजर्जरं पतत्यवंशं परिणामपेशलं किमौषधं पृच्छसि मूढदुर्मते निरामयं रामकथामृतं पिब हे रामभद्राश्रय हे कृपालो हे भक्तलोकैकशरण्यमूर्ते पुनीहि मां त्वच्छरणारविन्दं जगत्पवित्रं शरणं ममास्तु नीलाभद्रेह निखिलेश जगानिवास राजीवनेत्र रमणीय गुणाभिराम श्रीदाम दैत्यकुलमर्दन रामचन्द्रं त्वत्पादपद्ममनिशं कलयामि चित्ते श्रीरामचन्द्रं करुणाकर दीनबन्धो सीतासमेत भरताग्रज राघवेश पापार्तिं भञ्जन भयातुर दीनबन्धो पापाम्बुधौ पतितमुद्वर मामनाथम् इन्दीवरदलश्याममिन्दुकोटिनिबाननं कन्दर्पकोटिलावण्यं वन्देऽहं रघुनन्दनम् इति श्री बोधेन्द्र सरस्वती कृत श्रीराम कर्णामृतम्।